नमो नमः, अहम् ईशा शुक्लः अस्मि। नमो नमः, अहम् प्रणव शुक्लः अस्मि। अधुना वयं राजकोट नगर मध्ये रामकृष्ण मंदिरे अस्मि। ईशा भगिनी, अत्र रामकृष्ण आश्रमस्य अतीव सुंदरम अद्भुतम परिसरम अस्ति, पश्यतु। आम्। अत्र उपवनम अति सुंदरम रमणीयम च वर्तते। उपवने अनेकानि वृक्षाः सन्ति। भारतमातुः मानचित्र, विवेकानंदस्य मानचित्र अपि अस्ति। अत्र विवेकानंद रथ अस्ति। रथे विवेकानंदस्य मूर्ति अस्ति। अत्र विवेकानंदस्य ध्यान केंद्रम वर्तते। हां, अत्र पुस्तकालय अपि अस्ति। आम, विवेकानंदः एवं तस्य गुरु श्री रामकृष्ण परमहंसस्य चिंतनं यत्र वर्तते ते तानि पुस्तकानि बहवः सन्ति। आम, तेषां विक्रय केंद्र अपि अस्ति। तरि भवन्तः सर्वे अपि आगच्छन्तु एवं अत्र विवेकानंदस्य तथा रामकृष्णस्य दर्शनं कुर्वन्तु। भगिनी, अन्य किं प्रवृत्ति चालयन्ति अत्र? अत्र पुस्तक विक्रयणं, ध्यान केंद्रं, बाल शिबिर अपि चलति। रामकृष्ण आश्रम राजकोट द्वारा ग्रामोत्थानस्य कार्यम् अपि भवति, दीनदुखिनां सेवाकार्यम् अपि भवति। अत्र चिकित्सालयः अपि अस्ति। रामकृष्ण आश्रम द्वारा विवेकानंदस्य चिंतनस्य प्रचार अर्थे विविधानि विद्यालयाः अपि प्रचलन्ति। अद्य किमर्थं भवति अत्र उपस्थिताः? रामकृष्ण मिशनस्य द्वारा एक नव एवं द्वादश कक्षायां कृते छात्राणां कृते प्रतियोगिता तत् प्रतियोगितायाः विजेता छात्राणां कृते अद्य राजकोटस्य श्री रामकृष्ण आश्रमे पुरस्कार वितरण समारंभः वर्तते। अत्र सर्वेषां सम्मानं भविष्यति एवं अस्माकं छात्राणां व्यक्तित्व निर्माण अर्थे विविधानि कार्यक्रमाः भविष्यन्ति। विविध स्वामी ही अत्र उपस्थिताः भविष्यन्ति। ते सर्वे आशीर्वादानः दास्यन्ति। तर्हि भवन्तः सर्वे अपि अत्र आगच्छन्तु तथा स्वज्ञानवर्धनं कुर्वन्तु। जयतु संस्कृतं, जयतु भारतं। उठो, जागो, ध्येय न प्राप्ति थाय त्यासुदी मंड्या रहो। भारत मातुः जयः।